त्वं हि मन्यो विभूत्योया स्वयम्भूद्भावो विश्वदर्शनिस्सहरिस्सहावानस्मा भागस्तन्नवपरेतोऽस्मिदभकृत्वा विषस्य प्रचेतः कदज्जिहेलाहोस्वादनः यमेहि अयन्ते अस्युपमेख्यर्वान् प्रतीचेनः सहुरे विश्वधायः मन्या वज्रन्नभिमामाववृत्स्वहनावदस्यो नदवोऽध्यापे अभिप्रेहि दक्षिणतो भवा मेधा वृत्राणि जङ्घना बभूरि जुहोमिते धरुणं मध्वो अग्रमुभावुपांशु प्रथमाभिभावा त्वया मन्यो सरथमारुजन्तो अर्षमाणासो दृशितामरुत्वः तिग्मेशवायुधारं दिशानाभिप्रयौ धुनरो अग्निरूपाः अग्निर्वमन्यात्विषितः सहस्वधेनानीर्नः सहुरे हूतयेधि हत्वाय शत्रून् विभजस्व वेदो निमानो विमृधो नदस्व सहस्वमन्यो अभिमातिमस्मे रुजन् मृणन् प्रमृणन् प्रेहि शत्रून् उग्रन्ते पाजो नन्वारुरुध्रे वशे वसन्नयसजेकजत्वम् एको बहूनामसि मन्यवेलितो विषं विषं युतजे संधिजाति अकृत्वरुक्त्वया घोषयाय ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवं ध्रुवेण हविषा तस्मै देवादिब्रुवन् अयं च ब्रह्मणस्पतिः पर्वतजिवा विचाचलिः इन्द्रजिवेह ध्रुवस्तिष्ठा इह राष्ट्रमुधारय अभितिष्ठपृदन्यतः अधरे सन्तु शत्रवः इन्द्रजिवौ वृत्रः तिष्ठा अपः क्षेत्राणि सञ्जयन् इन्द्रयेण मदे धरतु ध्रुवा जुषतां कांसोऽस्मितां हिरण्यप्राकाराणां ज्वलन्तीं धृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवन्तां त्वामिहोपक्वये श्रियो चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारा तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां तां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुरन्तु मायात्तरायास्य वाक्या अलक्ष्मीः उपैतु मां देवसखकीर्तिश्च मणिनाथः प्रादुर्भूतोऽस्ति राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठावलक्ष्मीर्नाशयाम्यहो अभूतिमथ वृद्धिं च सर्वान् निर्नुद मे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्गरि నందమూరి తారక రామారావు ట్రస్ట్ భవన శంకుస్థాపన మహోత్సవ శుభకర్మణి సంభవత్యపి మంత్రలోపే తంత్రలోపే క్రియాలోపే భక్తిలోపే శక్తిలోపే శతమానం భవతి శతాయ పురుషస్యేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్టతి శ్రీకాంతాయ కళ్యాణ కళ్యాణ నిధరేద్ధినాం శ్రీ వెంకటనివాసాయ శ్రీనివాసాయ మంగళం శుభగం శుభం. శుభం.